कालिकवचम् भैरवव्यावुवाच कालीपूजा श्रुता नाथ भवश्च विविधः प्रभु इदानीं श्रोतुमिच्छामि कवचं कुर्वसूचितं तमेव शरणं नाथ त्राहि मां दुःखसङ्कटात्। भैरव उवाच रहस्यं शृणु वक्ष्यामि भैरवी प्राणवल्लभे श्रीजगन्मङ्गलं नाम कवचं मन्त्रविग्रहं पठित्वा धारयित्वा वा त्रैलोक्यं माहयेत् सनात् नारायणोऽपि जधृत्वा नारी भूत्वा महेश्वरं योगेशं शोभवानयत् जधृत्वा च रघुद्वः वरदृप्तान् जघानैव रावणादिनिशाचरान् यस्य प्रसादादिशोऽहं त्रैलोक्यविजयी प्रभु धनाधीप कुबेरोऽपि सुरेशो भूच्छचीपति एवं हि सकला देवा सर्वसिद्धीश्वरः प्रिये श्रीजगन्मङ्गलस्यापि कवचस्य ऋषिः शिवः छन्दोऽनुष्टुप्देवता च कालिका दक्षिणेरिता जगतां मोहने दुष्टनिग्रहे भक्तिमुक्तिषु योषिदाकर्षणे चैव विनियोगः प्रकीर्तितः। ॐ शिरो मे कालिका पातु क्रीङ्कारिकाक्षरी परा क्रीं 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 मे ललाटञ्च कालिका खड्गधारिणी हुं हुं पातु नेत्रयुग्मं ह्रीं ह्रीं पातु श्रुति मम दक्षिणे कालिके पातु घ्राणयुग्मं महेश्वरी क्रीं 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 रसनां पातु हुं हुं पातु कपोलकं वदनं सकलं पातु ह्रीं ह्रीं स्वाहा स्वरूपिणी द्वाविंशत्यक्षरी स्कन्धो महाविद्या सुखप्रदा खड्गमुण्डधरा काली सर्वाङ्गमभीतोऽवतु क्रीं हुं ह्रीं त्यक्षरी पातु चामुण्डा हृदयं मम ऐं हुं ॐ ऐं स्तनद्वयं ह्रीं फट् स्वाहा ककुत्सलम् अष्टाक्षरी महाविद्या भुजौ पातु स कर्त्रिका क्रीं क्रीं हुं हुं ह्रीं ह्रीं करो पातु सरक्षरी मम क्रीं नाभिं मध्यदेशं च दक्षिणे कालिके वतु क्रीं स्वाहा पातु पृष्ठन्तु कालिकाया दशाक्षरी ह्रीं ह्रीं दक्षिणे कालिके हुं ह्रीं पातु कटिद्वयं काली दशाक्षरी विद्या स्वाहा पातुरुयुग्मकम् ॐ ह्रीं क्रीं मे स्वाहा पातु कालिका जाननी मम काली ह्रीन्नाम विद्येयं चतुर्वर्गफलप्रदा क्रीं हुं ह्रीं पातु सा गुल्फं दक्षिणे कालिके वतु क्रीं हुं ह्रीं स्वाहा पातु चतुर्दशाक्षरी मम खड्गमुण्डधरा काली वरदा भयहारिणी विद्याभि सकलाभीषा सर्वाङ्गमभितोऽवतु काली कपालिनी कुल्ला कुरुकुल्ला विरोधिनी विप्रचित्ता तथुग्रोग्रप्रभा दीप्ता घनतिशः लीला घना बलाका च मात्रा मुद्रामिता च मम एता सर्वा खड्गधरा मण्डमाला विभूषिता रक्षन्तु दिग्विदिक्षु मां ब्राह्मी नारायणी तथा माहेश्वरी च चामुण्डा कौमारी चापराजिता वाराही नारसिंही च सर्वश्चामितभूषणा रक्षन्तु सायुधैर्दिक्षु विदिक्षु मां यथा तथा इत्येवं कथितं दिव्यं कवचं परमाद्भुतं श्रीजगन्मङ्गलं नाम महामन्त्रोघविग्रहं त्रैलोक्याकर्षणं ब्रह्म कवचं मनमुखोदितं गुरुभुजां विधायाथ गृह्णीयात् कवचं ततः कवचं त्रिसकृद्वापि यावज्जीवं च वा पुनः एतत् श्रुतार्थमावृत्य त्रैलोक्य विजयी भवेत् त्रैलोक्यं शुभयत्येव
कवचस्य प्रसादतः महाकवीर्भवेन्वासात् सर्वसिद्धिस्वरो भवेत् पुष्पाञ्जलिं कालिकायै मूलेनैव पठेत् सकृत् शतवर्षसहस्राणां पूजया फलमाप्नुयात् भुर्जे विलिखितं चैतत् स्वर्णस्थं धारयेद् यदि शिखायां दक्षिणे बाहु कंठे वा धारयेद् यदि त्रैलोक्यं मोहयेत् क्रोधात् त्रैलोक्यं चूर्णयेत् शनात् पुत्रवान् बलवान् श्रीमान् नानाविद्यानिधिर्भवेत् ब्रह्मास्त्रादीनि शस्त्राणि तद्गात्रस्पर्शने ततः नाशामयन्ति या नारी बन्ध्या वा मृतपुत्रिणी कंठे वामबाहो वा कवचस्य च धारणात् बाह्वपत्या जीववत्स भवत्वेव न संशय न देयं परशिष्येभ्यो ह्यभक्तिभ्यो विशेषतः शिष्येभ्यो भक्तियुक्तेभ्यश्चान्यथा मृत्युमाप्नुयात् स्पर्धा मूर्धया कमला वाग्देवी तन्मुखे वसेत् पौत्रान्तं स्थैर्यमास्थाय निवसत्वेव निश्चितम् इदं कवचमज्ञात्वा यो जपेत् कालिदक्षिणां शतलक्षं प्रजप्त्वा हि तस्य विद्वान् सिद्ध्यति न शस्त्रघातमप्नोति सोचिरान् मृत्युमप्नुयात् इति भैरवतन्त्रे भैरवी भैरवत् संवादे कालिकल्पे कालिकवचं समाप्तम्। ॐ जयन्ती मंगला काली भद्रकाली कपालिनी दुर्गा शिवा क्षमाधात्री स्वाहा स्वधा नमोस्तुते।